एकोन नवतितमः सर्गः गंगातरणम् व्युष्य रात्रिं तु तत्रैव गंगाकूले स राघवः भरतकल्यमुत्थाय शत्रुघ्नमिदमब्रवीत् शत्रुघ्नोत्तिष्ठ किं शेषे निषादाधिपतिं गुहं शीघ्रमानय भद्रं ते तारयिष्यति वाहिनीं जागर्मिनाहं स्वपिमि तमेवार्यं विचिन्तयन् इत्येवमब्रवीत् भ्रात्रा शत्रुघ्नोऽपि प्रचोदितः इति संवदतोरेवम् अन्योन्यं नरसिंहयोः आगत्य प्राञ्जलिकाले गुहो भरतमब्रवीत् कच्चित् सुखं नदीतीरे वात्सीकाकुत्स्थशर्वरीं कच्चित् ते सह सैन्यस्य तावत् सर्वमनामयम् गुहस्य तत्तु वचनं श्रुत्वा स्नेहादुदीरितं रामस्यानुवशो वाक्यं भरतोऽपीदमब्रवीत् सुखान शर्वरी राजन् पूजिताश्चापि ते वयं गंगां तु नौभिर्बह्वीभिः दाशा सन्तारयन्तु नः ततो गुहस्सं त्वरितं श्रुत्वा भरतशासनं प्रतिप्रविश्य नगरं तं ज्ञातिजनमब्रवीत् उत्तिष्ठत प्रबुध्यध्वं भद्रमस्तु च वः सदा नावसमनुकर्षध्वं तारयिष्याम वाहिनीं ते ततोक्था समुत्थाय त्वरिता राजशासनात् पञ्चनावां शतान्याशु समानिन्युः समन्ततः अन्या स्वस्तिक विज्ञेया महाघण्टाधरावराः शोभमाना पताकाभिः युक्तवाता सुसंहताः तत स्वस्तिक विज्ञेयां पाण्डुकम्बल संवृतां सनन्दि घोषां कल्याणीं गुहो नावमुपाहरत् तामारुरोह भरतः शत्रुघ्नश्च महायशाः कौसल्या च सुमित्रा च याश्चान्या राजयोषितः पुरोहितश्च तत्पूर्वं गुरवो ब्राह्मणाश्च ये अनन्तरं राजदाराः तथैव शकटापणाः आवासमादीपयतां तीर्थं चाप्यवगाहतां भाण्डानि चाददानानां घोषस्त्रिदिवमस्पृशत् पताकिन्यस्तुतानावह स्वयं दाशैरधिष्ठिताः वहन्त्यो जनमारूढं तदा सम्पेतुराशुगाः नारीणामभिपूर्णास्तु काश्चित् काश्चिच्च वाजिनां काश्चिदत्र वहन्ति स्म यानयोग्यं महाधनम् तास्म गत्वा परं तीरम् अवरोप्य च तं जनं निवृत्ता काण्डचित्राणि क्रियन्ते दाशबन्धुभिः स वै जयन्तास्तु गजाः गजारोह प्रचोदिताः तरन्तस्म प्रकाशन्ते सध्वजा इव पर्वताः नावश्चारुरुहुश्चान्ये प्लवैस्तेरुस्तथा परे अन्ये कुम्भघटैस्तेरुः अन्ये तेरुश्च बाहुभिः सा पुण्या ध्वजिनी गङ्गा दाशैः संतारिता स्वयं मैत्रे मुहूर्ते प्रययौ प्रयागवनमुत्तमम् आश्वासयित्वा च चमो महात्मा निवेशयित्वा च यतोपजोषम् द्रष्टुं भरद्वाजमृषिप्रवर्यं ऋत्विग्भृतः सन् भरतप्रतस्थे स ब्राह्मणस्याश्रममभ्युपेत्य महात्मनो देवपुरोहितस्य ददर्श रम्योटजवृक्षषण्डं महद्वनं विप्रवरस्य रम्यम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे गंगातरणं नाम एकोननवतितमः सर्गः।